सर्वावद्यजलग्रहैरनुपमैः कामादिभङ्गाकुले। नानाविभ्रमदुर्भ्रमे मितभयस्तोमादिफेनोत्कटे। दुःखोत्कृष्टविषे समुद्धर गुरो मामग्नरूपम् सदा। राघवेन्द्रगुरुस्तोत्रम् यः पठेद्भक्तिपूर्वकम् तस्य कुष्ठादिरोगाणाम् निवृत्तिस्त्वरया भवेत्। अन्धोऽपि दिव्यदृष्टिः स्यादेडमूकोऽपि वाक्पतिः। पूर्णायुः पूर्णसम्पत्तिस्तोत्रस्यास्य जपाद्भवेत्। यः पिबेज्जलमेतेन स्तोत्रेणैवाभिमन्त्रितम् तस्य कुक्षिगता दोषाः सर्वे नश्यन्ति तत्क्षणात्। यद्वृन्दावनवासाद्य पङ्गुः खञ्जोऽपि वा जनः स्तोत्रेणानेन यः कुर्यात् प्रदक्षिणनमस्कृति। स जङ्घालो भवेदेव गुरुराजप्रसादतः। सोमसूर्योपरागे च पुष्यार्कादिसमागमे। योऽनुत्तममिदम् स्तोत्रमष्टोत्तरशतम् जपेत्। भूतप्रेतपिशाचादिपीडा तस्य न जायते। एतत् स्तोत्रम् समुच्चार्य गुरोर्बृन्दावनान्तिके। दीपसंयोजनाज्ञानम् पुत्रलाभो भवेद्ध्रुवम्। परवादिजयो दिव्यज्ञानभक्त्यादिवर्धनम्। सर्वाभीष्टप्रवृद्धिः स्यान्नात्र कार्या विचारणा। राजचोरमहाव्याघ्रसर्पनक्रादिपीडनम् न जायतेऽस्य स्तोत्रस्य प्रभावान्नात्र संशयः। यो भक्त्या गुरुराघवेन्द्रचरणद्वन्द्वम् स्मरन् यः पठेत् स्तोत्रम् दिव्यमिदम् सदा न हि भवेत् तस्य सुखम् किञ्चन। किन्त्विष्टार्थसमृद्धिरेव कमलानाथ प्रसादोदजात्। कीर्तिर्दिग्विदिता विभूतिरतुला साक्षी हजास्योऽत्र हि। इति श्रीराघवेन्द्रार्य गुरुराजप्रसादतः कृतम् स्तोत्रमिदम् पुण्यम् श्रीमद्भिर्ह्यपणाभिधैः। पूज्याय राघवेन्द्राय सत्यधर्मरताय च भजताम् कल्पवृक्षाय नमताम् कामधेनवे। आपादमौलिपर्यन्तम् गुरूणामाकृतिम् स्मरेत्। तेन विघ्नाः प्रणश्यन्ति सिद्ध्यन्ति च मनोरथाः। दुर्वादिध्वान्तरवजे वैष्णवेन्दीवरेन्दवे। श्रीराघवेन्द्र गुरवे नमोऽत्यन्तदयालवे। मूकोऽपि यत्प्रसादेन मुकुन्दशयनायते। राजराजायते रिक्तो राघवेन्द्रम् तमाश्रये। गुरुः श्रीराघवेन्द्रार्य त्वामहं शरणं गतः। आयुरारोग्यमैश्वर्यम् दत्त्वा त्वम् रक्ष रक्ष माम्। गुरुः श्रीराघवेन्द्रार्य त्वामहं शरणं गतः। ज्ञानम् भक्तिम् च वैराग्यम् दत्त्वा त्वम् रक्ष रक्ष माम्। इति श्रीमदप्पणाचार्यविरचित श्रीराघवेन्द्रस्तोत्रम्। हरिः ओम्। अथ श्रीराघवेन्द्रस्तोत्रम्। ॐ श्रीपूर्णबोधगुरुतीर्थपयोब्धिपारा कामारिमाक्षविषमाक्षशिरस्पृशन्ति पूर्वोत्तरामिततरङ्गचरत्सु हंसा देवालिसेवितपराङ्घ्रिपयोजलग्ना। जीवेशभेदगुणपूर्तिजगत्सु सत्त्वनीचोच्चभावमुखनक्रगणैः समेता दुर्वाद्यजापतिगिलैर्गुरुराघवेन्द्रवाग्देवता सरिदमो विमलीकरोतु। श्रीराघवेन्द्रः सकलप्रदाता स्वपादकञ्जध्वजभक्तिबद्ध्यः अघाद्रिसम्भेदनदृष्टिवज्रः क्षमासुरेन्द्रोऽवतु माम् सदायम्। श्रीराघवेन्द्रो हरिपादकञ्जनिषेवणाल्लब्धसमस्तसम्पत् देवस्वभावो दिविजद्रुमोऽयमिष्टप्रदो मे सततम् स भूयात्। भव्यस्वरूपो भवदुःखतूलसङ्घाग्निचर्यः सुखधैर्यशाली समस्तदुष्टग्रहनिग्रहेशो दुरत्यजोप।